Audio Jungle. Audio Jungle. ॐ पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। या सा पद्मा समस्ता विपुलकटितटि पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तमभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रियैर्मणिघनखचितैस्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसुगृहे सर्वमाङ्गल्ये लक्ष्मी श्रीरत्नधामेश्वरी दासीभूत समस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्त्रकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशोपाशमभीतिमुद्रां करे वहन्तीं कमलासनस्था बालार्ककोटिप्रतिभात्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तु ते। महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। అందుకో.